दैवशक्तिकी शत्रुविजयमुनकु ॐ श्रीमेधादक्षिणामूर्ति अष्टोत्तरशतनामावलि स्फटिकरजितवर्णं मौक्तिकामक्षमाला ममृतकलशविद्या ज्ञानमुद्राप्रदायकं ददतमुरगरक्षं चन्द्रचूडं त्रिनेत्रं विद्रुतविविधभूषं दक्षिणामूर्तिमीदे ॐ श्री श्रीदक्षिणामूर्ति अष्टोत्तर शतनामावली ॐ ॐकाराचलसिंहेन्द्राय नमः ॐ ॐकारोज्जानकोकिलाय नमः ॐ ॐकारनीडसुखराजे नमः ॐ कारार्णवपकुञ्जराय नमः ॐ नगराजसुताजानये नमः ॐ नगराजनिजालयाय नमः ॐ नवमाणिक्यमालाढ्याय नमः ॐ नवचन्द्रशिखामनये नमः ॐ नन्दिताशेषमौनीन्द्राय नमः वों नन्दीशादिमदेशिकाय नमः ॐ महानलसुधासाराय नमः ॐ मोहाम्बुजसुधाकराय नमः ॐ मोहान्धकारतरनये नमः ॐ मोहोत्पलनवोमनये नमः ॐ भक्तज्ञानाब्धिसीतांशवे नमः ॐ भक्तज्ञानतृणानलाय नमः ॐ भक्ताम्बोजसहस्रांशवे नमः ॐ भक्तकेकिगणागणाय नमः ॐ भक्तकैरवराकेन्दवे नमः ॐ भक्तकोटिदिवाकराय नमः ॐ गजाननादिसम्पूज्याय नमः ॐ गजचर्मोज्वलाकृतये नमः ॐ गङ्गाधवल दिव्याङ्गाय नमः ॐ गङ्गामङ्गलसज्जटाय नमः ॐ गगनाम्बरसंविताय नमः ॐ गगनामुक्तमोद्दजाय नमः ॐ वदनाब्जचिताब्दश्रिये नमः ॐ वदनेन्दुस्पुरदिशाय नमः वों वदरानैकनिपुण्याय नमः ॐ वरवीनोज्ज्वलत्कराय नमः ॐ वनवाससमुल्लासाय नमः ॐ वनवीरैकलोलुपाय नमः ॐ तेजःपुञ्जगणाकाराय नमः ॐ तेजसामपि बासकाय नमः ॐ विनेयानां तेजप्रदाय नमः वों तेजोमयनिजाश्रमाय नमः वों दमितानङ्गसङ्ग्रामायै नमः वों दरहासजिताङ्गनाय नमः ॐ दयारससुधासिन्धवे नमः ं दरिद्रधनसेवदये नमः वों क्षीरेन्दुस्फटिकाकाराय नमः वों क्षीरेन्दुमकुटोज्ज्वलाय नमः क्षीरोपहार क्षीरोपहाररसिकाय नमः वों क्षिप्रैश्वर्यफलप्रदाय नमः वों, वों, वों नानाभरणमुग्धाय नमः नारी सम्मोहनाकृतये नमः वों नादब्रह्मरसास्वादिने नमः वों नागभूषणभूषिताय नमः वों मूर्तिनिन्दितकन्दर्पाय नमः वों मूतमूतजगद्वपुषे नमः वों मूकाज्ञानतमोबानवे नमः ं मूर्तिमत्कल्पपादपाय नमः वों तरुणादित्यसङ्काशाय नमः वों तन्त्रीवादनतत्पराय नमः वों तरुमूलैकनिलयाय नमः वों तप्तजाम्बूनदप्रभाय नमः वों तत्त्वपुस्तकोल्लसत्पानये नमः ं तपनोडुपलोचनाय नमः वं यमसन्नुतसच्चित्तये नमः वों यमसंयमसंयुताय नमः वों यतिरूपधराय नमः वों मौनिने नमः वों यतीन्द्रोपास्यविग्रहाय नमः वों मन्दारहाररुचिराय नमः ं मदनायुतसुन्दराय नमः वों मन्दस्मितलसद्वक्त्राय नमः वों मधुराधरपल्लवाय नमः वों मञ्जीरमञ्जुपादाब्जाय नमः वों मणिपट्टोल्लसत्कटये नमः वं हस्ताङ्कुरितचिन्मुद्राय नमः ॐ ठयोगपरोत्तमाय नमः ॐ हंसजप्याक्षमालाज्याय क्षमाराज्याय नमः वों हंसेद्राराज्यपादुकाय नमः ॐ मेरुश्रृङ्गतटोल्लसाय नमः ॐ मेघस्यामनोहराय नमः ॐ मेधाकुरालवालाग्र्याय नमः ॐ मेधापक्वफलद्रुमाय नमः ॐ धार्मिकान्तर्गुहावासाय नमः ॐ धर्ममार्गप्रवर्तकाय नमः ॐ दामत्रयनिजारामाय नमः ॐ धर्मोत्तममनोरथाय नमः ॐ प्रबोधोदारदीपश्रिये नमः ॐ प्रकाशितजगत्त्रयाय नमः ॐ प्रज्ञाचन्द्रशिलाचन्द्राय नमः ॐ प्रज्ञामणिवराकराय नमः वं ज्ञान्तरान्तरभासात्मने नमः ओं ज्ञातृजातिविडूरगाय नमः ओं ज्ञानाय अद्वैतदिव्याङ्गाय नमः तृजातिकुलागताय नमः ॐ प्रसन्नपारिजाताग्राय नमः वों प्रणताच्यब्दिबाडवाय नमः वों प्रमाणभूताय नमः वों भूतानं प्रमाणभूताय नमः वों प्रपञ्चहितकारकाय नमः वों यत्तत्त्वमसि संवेद्याय नमः ं यक्षगेयात्मवैभवाय नमः वं यज्ञादिदेवतामूर्तये नमः वं यजमानवपुद्धराय नमः ॐत्राधिपतिविश्वेशाय नमः ओं छत्रचामरसेविताय नमः वों चन्दशास्त्रादिनिपुणाय नमः वो चलजात्यादिदूरगाय नमः ं स्वाभाविकसुखैकात्मने नमः ॐ स्वानुभूतरसोदये नमः ओं स्वाराज्यसम्पदध्यक्षाय नमः ॐ स्वात्मा राममहामतये नमः ॐ हाटकाबज ॐ हाटकाबजटाजूटाय नमः मण्डलाय नमः ॐ हालो हलो ज्वलगलाय नमः ॐ हारायुतमनोहराय नमः